कादम्बरी सुखनासोपदेशः। एवं समतिक्रामत्सु केषुचित् दिवसेषु राजा चन्द्रापीडस्य यवराज्याभिषेकं चिकेषु प्रतिहारानुपकरणसंहारसंग्रहार्थम् आदिदेश। समुपस्थित युवराज्याभिषेकं च तं कदाचित् दर्शनार्थम् आगतम् आरुणविनयमपि विनीततरमिच्छन् कर्तुं सुखनासः सविस्तरं वाच। तात चन्द्रापीड विधिवेदितव्यस्य अधीतसर्वशास्त्रस्य तेनाल्पमपि उपदेष्टव्यमस्ति। केवलं च निसर्गतैव अभानुवेद्यं रत्नालोकछेद्यम् अप्रदीपप्रभापनीयम् अतिगहनं तमो यौवनप्रभवम्। अपरिणामोपशमो दारुणो लक्ष्मीमतः कष्टम् अनञ्जनभक्तिसाध्यम् अपरम् ऐश्वर्यतिमिरान्धत्वम् अशिशिरोपचारहार्यो अतितीव्रः दर्पदाह ज्वरोस्मा। सततम् अमूलमन्त्रसंज्ञः विषमो विषय विषास्वादमोहः नित्यमस्नानशौचबाध्य बलवान् रागमलावलेपः अजस्रम् अक्षपावसानप्रबोधा घोरा च राज्यसुखसन्निपातनिद्रा भवति इत्यतः विस्तरेण अभिधीयते। गर्भेश्वरत्वम् अभिनवयौवनोत्तम अप्रतिमरूपत्वम् अमानुषशक्तित्वं चेति महतीयं खलु अनर्थपरम्परा। सर्वाभिनयानाम् एकैकमपि येषाम् आयतनं किमुत समवायः। यौवनारम्भे च प्रायः शास्त्रजलप्रक्षालन निर्मलापि कालुष्यमुपयाति बुद्धिः अनुज्जिद्धवलतापि सरागैव भवति यूनां दृष्टिः। अपहरत् च वात्यव शुष्कपत्रं समुद्भूतरजोश्रान्ति अतिदूरम् आत्मीक्षया यौवनसमये पुरुषं प्रकृतिः। इन्द्रियहरिणहारिणी च सत्तम् अतिदूरन्तेयम् उपभोगमृगतृष्णिका नव यौवनकषायितात्मनश्च सलिलानिव तान्यव विषयस्वरूपाण्यास्वाद्यमानानि मधुरतराणि आपतन्ति मनसः। नाशयत् च दिग्मोहः योन्मार्गप्रवर्तकः पुरुषम् अत्यासङ्गो विषयेषु। भवादृशा एव भवन्ति भाजनानि उपदेशानाम् अपगतमलैः मनसि स्फटिकमणौ इव रजनीकर्कभस्तियो विसन्ति सुखेन उपदेशगुणाः। गुरुवचनमलमपि सलिलमिव महदुपजनयति। श्रवणस्थितं शूलम् अभव्यस्य इतरस्य तु करणैव शङ्खाभरणम् आंशोभासमुदयम् अधिकतरम् उपजनयति। हरति च सकलम् अतिमलिनमपि अन्धकारमिव दोषजातं प्रदोषसमये निशाकर इव। गुरूपदेशापसं हेतुर्वयः परिणाम इव फलितरूपेण शिरसिज जालम् अमलीकुर्वन् गुणरूपेण तदेव परिणमयति। अयमेव च अनास्वादितविषयरसस्य तेकाल उपदेशस्य कुसुमसरप्रहार जर्जरिते हृदये जलमेव गलति उपदिष्टम्। चन्दनप्रभो न दहति किमनलः किं वापसं हेतुनापि न प्रचण्डतरी भवति वाडवा नलो वारिण। गुरूपदेशश्च नाम पुरुषाणाम् अखिलमलप्रक्षालनक्षमम् अजलं स्नानम्। अनुपजात फलितादिवैरूप्यम् अजरं वृद्धत्वम् अनारोपित मेधोदोषं गुरुकर्णम् असुवर्णविरचनम् अग्राम्यं कर्णाभरणम् अतीतज्योतिरालोकः नोद्वेगकरः प्रजागरः। विशेषेण राज्ञां विरलाः तेषां वदिष्ठारः प्रतिशब्दकैव राजवचनम् अनुगच्छन्ति जनोभयात्। उद्दामदर्प स्वयथोस्थगितश्रमण विवराश्चोपदिश्यमानमपि न ते शृण्वन्ति मानमपि ते न शृण्वन्ति। शृण्वन्तोऽपि च गजनिमीलितेनावधीरयन्तः खेदयन्ति हितोपदेशदायिनो गुरून्। अहङ्कारदाह ज्वरमूर्च्छान्धकारिता विफला हि राजप्रकृतिः। अलीकाभिमानोन्मादकारिणी धनानि राज्यविष विकारतन्द्राप्रदा राजलक्ष्मीः। आलोक्य तावत् कल्याणाभिनिवेशी लक्ष्मीमेव प्रथमम्। इयं हि सुभटखड्गमण्डलोत्पल वन विभ्रमभ्रमरी लक्ष्मीः क्षीरसागरात् पारिजातपल्लवेभ्यो रागम् इन्दुसकलात् एकान्तवक्रताम् उच्चैश्रवसश्चञ्चलतां कालकूटान् मोहनशक्तिं मदिरायाः मदं कौस्तुभमणेः अतिनष्टुर्यम् इत्येतानि सहवासपरिचयवशात् विरह विनोदचिह्नानि गृहीत्वा एव उद्गता। न हि एवं विधम् अपरम् अपरिचितमिह जगति किञ्चिदस्ति यथा इयम् अनार्या लब्धापि खलु दुःखेन परिपाल्यते। दृढगुणपाशसन्दान्निस्पन्दीकृतापि नश्यति। उद्दामदर्पभटसहस्रोल्लासितासि लता पञ्जरविधृतापि अपक्रामति। मदजलदुर्दिनान्धकार गजघटित घनघटा परिपालितापि प्रपलायते।
न परिचयं रक्षति नाभिजनम् इक्षते न रूपम् आलोकयते न कुलक्रमम् अनुवर्तते न शीलं पश्यति न वैदग्ध्यं गणयति न श्रुतम् आकर्णयति न धर्मम् अनुरुध्यते न त्यागमाद्रियते न विशेषज्ञतां विचारयति नाचारं पालयति न सत्यम् अवबुध्यते न लक्षणं प्रमाणीकरोति गन्धर्वनगरलेखिव पश्यते एव नश्यति। अद्यापि आरूढ़ मंदर परिवर्तावर्त भ्रांति जनित संस्कार एव परिभ्रमते कमलनी संचरण व्यतिकर लग्न नलिन नाल कंठकक्षतेव न किंचिदपि निर्भरम आबध्नाति पदम्। अधिप्रयत्न विधृतापि परमेश्वर गृहेषु विविध गंधगज गंड मधुपान मत्तीव परिस्खलति पारुष्यमिवोपशिक्षितुम् असिधारासु निवसति। विश्वरूपत्वमिव ग्रहीतुमाश्रिता नारायणमूर्तिम् अप्रत्यय बहुला च दिवसान्तकमलमिव समुपचित मूलदण्डकोशमण्डलमपि मुञ्चति भूभुजम्। लतेव बिटपकान् अध्यारोहति गङ्गेव वसुजन्यपि तरङ्गबुद्बुद चञ्चला दिवस्कर गतिरिव प्रकटित विविधसङ्क्रान्तिः पातालगुहैव तमो बहुला हिडिम्बेव भीमसाहसैक आहारी हृदया प्रावृडिव चिरद्युतिकारिणी दुष्टपिशाचीव दर्शितानेकपुरुषोच्छाया स्वल्पसत्त्वम् उन्मत्ति करोति। सरस्वती परिगृहीतम् ईर्ष्यैव नालिङ्गति जनं गुणवन्तम् अपवित्रमिव न स्पृशति उदार सत्त्वम् अमङ्गलमिव न बहुमन्यते सुजनम् अनिमित्तमिव न पश्यति अभिजातम् अहिमिव लङ्घयति शूरं कंटकमिव परिहरति दातारं दुःस्वप्नमिव न स्मरति विनीतं पातकिनमिव नोपसर्पति मनस्विनम् उन्मत्तमिवोपहसति परस्पर विरुद्धं चेन्द्रजालमिव दर्शयन्ति प्रकटयति जगति निजं चरितं तथा हि सततम् उस्माळमारोपयन्त्यपि जाड्यम् उपजनयति उन्नतिम् आदधानापि नीचस्वभावताम् आविष्करोति तो विराजसम्भवापि तृष्णां संवर्धयति ईश्वरतां दधानापि यस्य प्रकृतित्वम् आतनोति बलोपचयम् आहरन्त्यपि लघिमानम् आदधाति अमृतसहोदरापि कटुविपाका विग्रहवत्यपि अप्रत्यक्षदर्शना पुरुषोत्तमरतापि खलजनप्रिया रेणुमयीव स्वक्षमपि कलुषीकरोति यथा यथा चेयं चपला दीप्यते तथा तथा दीप्सिकेव कज्जलमलिनमिव कर्म केवलम् उद्भवति तथा हि इयं सम्मर्दं वारिधारा तृष्णाविषवल्लीनां व्याधगीतिरिन्द्रिय मृगाणां परामर्शधूमलेखा सच्चरितचित्राणां विभ्रमशय्या मोहदीर्घनिद्राणां निवासजीर्णबलभिः धनमदपिशाचिकानां तिमिरोद्गतिः शास्त्रदृष्टीनाम्। पुरःपताका सर्वाभिनयानाम् उत्पत्तिनिम्नका क्रोधावेगग्राहाणाम् आपानभूमिः विषयमधूनां सङ्गीतशाला भ्रुविकारनाट्यानाम् आवासदेवी दोषासी विषाणाम् उत्सारण वेत्रलता सत्पुरुष व्यवहाराणाम् अकाल प्रावृट गुणकलहंसकाणां विसर्पण भूमिर्लोकापवाद विस्फोटकानां प्रस्तावना कपटनाटकस्य कदलिका कामकर्णः मध्यशाला साधुभावस्य राहुजिह्वा धर्मेन्दुमण्डलस्य नहितं पश्यामि यो हि अपरिचितया चितयानया न निर्भरम् उपगूढः यो वा न विप्रलब्धः यतो हि नियतम् इयम् आलेख्यगतापि चलति पुस्तमय्यपि इन्द्रजालमाचरति उत्कीर्णापि विप्रलभते श्रुतापि अविसन्धत्ते चिन्तितापि वञ्चयति एवं विधयापि चानया दुराचारया कथमपि दैववशेन परिगृहीताः विक्लवाः भवन्ति राजानः सर्वाभिनयाधिष्ठानताञ्च गच्छन्ति तथा हि अभिषेक समय एवैषां मंगलकलश जलैरिव प्रक्षाल्यते दाक्षिण्यम् अग्निकार्य धूमिनिव मलिनीक्रियते हृदयं पुरोहितकुश सम्मार्जनीभिः इवापनीयते क्षान्तिः उष्णी च पट्टबन्धीनिवावच्छाद्यते जरागमनस्मरणम् आतपत्रमण्डलेनिवापवार्यते परलोकदर्शनं चामरपवनैरिवापह्रियते सत्यवादिता वेददण्डैरिवोत्सार्यते सार्यन्ते गुणाः जयशब्दकल्कलैरिव तिरस्क्रियन्ते साधुवादाः ध्वजपटपल्लवैरिव परामृश्यते यशः केचित् श्रम्बस शिथिलशकुनिकलपुट चपलाभिः कद्योतोन्मेष मुहूर्तमनोहराभिः मनस्विजन गर्हिताभिः सम्पद्भिः प्रलोभ्यमानाः धन लवलाभावलेप विस्मृत जन्मानोनेकदोषोपचितेन दुष्टासृजीव रागावेशेन बाध्यमानाः विविध विषयग्रासलालसैः पञ्चभिः अपि अनेकसहस्रसङ्ख्यैरिवेन्द्रियैः आयास्यमानाः प्रकृतिचञ्चलतया लब्धप्रसरणेन एकेनापि सहस्रतामिवोपगतेन मनसा आकुलीक्रियमाणा विह्वलतामुपयान्ति।
पुनः ग्राहैरिव गृह्यन्ते, भूतैरिवाभिभूयन्ते, मन्त्रैरिव वेश्यन्ते, सत्त्वैरिवावष्टम्भ्यन्ते, वायुनिव विडम्यन्ते, पिशाचैरिव ग्रस्यन्ते। मदनशरैर्मर्मा हता इव मुख भङ्गसहस्राणि कुर्वते, धनुष्मणा पच्यमाना इव विचेष्टन्ते, गाढप्राहाराहता इव अङ्गानि न धारयन्ति, कुलीरा इव तिरिव परिभ्रमन्ति, अधर्म भग्नगतयः पंगव इव परिण संचार्यन्ते, मृषापवाद विषविपाक संजात मुखरोगाः इवातिकृष्ण जल्पन्ति। सप्तच्छत्तर इव कुसुमरजो विकारैः आसन्नवर्तिनां शिरस्सूलम् उत्पादयन्ति, आसन्नमृत्यु इव बन्धुजनमपि नाभिजानन्ति। उत्कुपितलोचना इव तेजस्विनो नेक्षन्ते, कालदष्टा इव महामन्त्रैरपि न प्रतिबुध्यन्ते, जातुषा भरडानिव सूक्ष्माणं न सहन्ते, दुष्टवारणा इव महामानस्तम्भ निश्चलीकृताः न गृह्णन्ति उपदेशं, तृष्णाविषमूर्छिताः कनकमयमिव सर्वं पश्यन्ति, इषविव पानवर्धितैक्ष्ण्याः परप्रेरिताः विनाशयन्ति, दूरस्य तान्यपि फलानिव दण्डविक्षेपैः महाकुलानि सातयन्ति। अकालकुसुमप्रसवा इव मनोहराकृतयोऽपि लोकविनाशे हेतवः, श्मशानाग्नय इवातिरौद्रभूतयः तैमीरिका इव दूरदर्शिनः, उपसृष्टा इव क्षुद्राधिष्ठितभवनाः श्रूयमाणा अपि प्रेतपटः इव द्विजयन्ति, चिन्त्यमाना अपि महापातकाध्यवसाय इवोपद्रवम् उपजनयन्ति। अनुदिवसम् आपूर्यमाणाः पापे नैवाद्मात मूर्तयो भवन्ति, तदवस्थाञ्च व्यसनसत शरभ्यतामुपगताः बल्मीकतृणाग्रावस्थिताः जलबिन्दवः इव पतितमपि आत्मानं नावगच्छन्ति, अपरितु स्वार्थनिष्पादनपरैः धनपिशितग्राचगृहैः आस्थाननलिनीपकैः द्यूतं विनोदैति परदाराभिगमनं वैदग्ध्यमिति मृगयाश्रमैति पानं विलासैति प्रमत्ता शौर्यमिति स्वदारपरित्यागः अभ्यसनिनेति गुरुवचनावधीरणम् अपरप्रणेयत्वमिति अजितभृत्यता सुखोपसेव्यत्वमिति नृत्यगीतवाद्यवेश्याभिषक्तिः रसिकतेति महापराध अनाकरणं महानुभावतेति परिभवसत्त्वं क्षमेति स्वच्छन्दता प्रभुत्वमिति देवावमाननं महासत्त्वेति वन्दिजनख्यातिः यश इति तरलता उत्साह इति अविशेषज्ञता अपक्षपातित्वमिति दोषानपि गुणपक्षम् अध्यारोपयद्भिः अन्तःस्वयमपि व्यसद्भिः प्रतारणकुशलैः धूर्तैः मानुषोचिताभिः स्तुतिभिः प्रतार्यमाणा भित्तमदमत्तचित्ता निश्चेतनतया तथैव इत्यात्मन्यारोपिता लीकाभिमानः मर्त्यधर्माणोऽपि दिव्यांशावतीर्णमिव सदैवतम् इव अति मानुषम् आत्मानम् उत्प्रेक्षमाणाः प्रारब्ध दिव्योचितचेष्टानुभावाः सर्वजनस्य उपहास्यताम् उपयान्ति। आत्मविडम्बनाञ्चानुजीविना जनेन क्रियमाणम् अभिनन्दन्ति, मनसा देवताध्यारोपणप्रतारणा सम्भूत सम्भावनो हताश्चान्तः प्रविष्टा परभुजद्वयम् इव आत्मबाहुयुगलं सम्भावयन्ति, त्वगन्तरित तृतीयलोचनं स्वललाटमासङ्कते। दर्शनप्रदानमपि अनुग्रहं गणयन्ति, दृष्टिपातमपि उपकारपक्षे स्थापयन्ति, सम्भाषणमपि संविभागमध्ये कुर्वन्ति, आज्ञामपि वरप्रदानं मन्यते, स्पर्शनमपि पावनम् आकलयन्ति, मिथ्यामाहात्म्य गर्वनिर्भराश्च न प्रणमन्ति देवताभ्यः, न पूजयन्ति द्विजातीन्, न मानयन्ति मान्यान्, न अर्चयन्ति अर्चनीयान्, नाभिवादयन्ति अभिवादनार्हान्, नाभ्युत्तिष्ठन्ति गुरून्। अनर्थकाय सान्तरित विषयोपभोगसुखमित्युपहसन्ति विद्वज्जनं, जरावैक्लव्यप्रलपितमिति पश्यन्ति वृद्धजनोपदेशम्, आत्मप्रज्ञापरिभव इत्यसूयन्ति सचिवोपदेशाय, कुप्यन्ति हितवादिनीं, सर्वथात्मभिनन्दन्ति तमालपन्ति, तं पार्श्वे कुर्वन्ति तं संवर्धयन्ति, तेन सह सुखमवतिष्ठन्ते, तस्मै दहति तं मित्रताम् उपनयन्ति, तस्य वचनं शृण्वन्ति, तत्र वर्षन्ति, तं बहुमन्यन्ते, तमाप्तताम् आपादयन्ति, यो हर्निशम् अनवरत उपरजिताञ्जलिः अधिदैवतमिव विगतान्यकर्तव्यस्तौति यो वा माहात्म्यम् उद्भावयति, किंवा तेषां साम्प्रतं येषाम् अतिनृशंसप्रायोपवेश निर्घृणकौटिल्यशास्त्रं प्रमाणम् अविचारक्रियाक्रूरैकप्रकृतेः पुरोदशो गुरवः पराविसन्धानपराः मन्त्रिणः उपदेष्टारः नरपतिशास्त्रभुक्तोज्झितायां लक्ष्म्यामासक्तिः मारणात्मकेषु शास्त्रेषु अभियोगः सहजप्रेमार्द्रहृदया अनुरक्ताः भ्रातरः उच्छेद्याः।
तदेवं प्रायेति कुटिल कष्टचेष्टा सहस्रदारुणे राज्यतन्त्रे अस्मिन् महामोहान्धकारिणि च यौवने कुमार तथा प्रयतेथाः यथा नोपहस्यसे जनैः न निन्द्यसे साध्वीः न धिक्रियसे गुरुभिः नोपलभ्यसे सुहृद्भिः न शोच्यसे विद्वद्भिः यथा च न प्रकाश्यसे विटैः न प्रहस्यसे कुशलैः न स्वाद्यसे भुजङ्गैः नावलोप्यसे सेवकवृकैः न वञ्चसे धूर्तैः न प्रलोभ्यसे वनिताभिः न विडम्ब्यसे लक्ष्म्या न नर्त्यसे मदेन नोन्मत्ती क्रियसे मदनेन नाक्षिप्यसे विषयैः नावकृष्यसे रागेण नापह्रियसे सुखेन कामं भवान् प्रकृत्यैव धीरः पित्रा च महता प्रयत्नेन समारोपित संस्कारः तरल हृदयम् अप्रतिबुद्धिश्च मदयन्ति धनानि तथापि भवद्गुणसन्तोषो मामेव मुखरीकृतवान् इदमेव च पुनः पुनः विधीयसे विद्वांसमपि सचेतनमपि महासत्त्वमपि अभिजातमपि धीरमपि प्रयत्नवन्तमपि पुरसंयं दुर्विनीता खलीकरोति लक्ष्मीरिति सर्वथा कल्याणैः पित्रा क्रियमाणम् अनुभवतु भवान् नव युवराज्याभिषेक मंगलम कुलक्रमागतामुद्भः पूर्वपुरुषैरूढां धुरम् अवनमय द्विस्तां शिरांसि उन्नमय स्वबन्धुवर्गम् अभिषेकानन्तरं च प्रारब्धदिग्विजय परिभ्रमन् विजितामपि तव पित्रा सप्तद्वीपाभूषणा पुनर्विजयोत्सव वसुन्धराम् अयं च ते काल प्रतापमारोपयितुम् आरूढप्रतापो हि राजा त्रैलोक्यदर्शिव सिद्धादेशो भवति इति तावद् अभिधाय उपससाम उपशान्त वचसि सुखनासे चन्द्रापीडस्ताभिः अमलाभिः उपदेशवाग्भिः प्रक्षालितैव उन्मीलितैव स्वच्छीकृतैव निर्मिष्टैव अभिषिक्तैव अभिलिप्तैव अलङ्कृतैव पवित्रीकृतैव उद्भासितैव प्रीतहृदयो मुहूर्तं स्थित्वा स्वभवनमाजगाम इति सुखनासोपदेशः।